श्रीगणेशाय नमः। ॐ अधुना शृणु देवस्य साधनं योगदं परं साधयित्वा स्वयं योगी भविष्यसि न संशयः। स्वानन्दः स्वविहारेण संयुक्तश्च विशेषतः सर्वसंयोगकारित्वात् गणेशो मायया युतः। विहारेण विहीनश्च योगो निर्मायिका स्मृतः संयोगाभेदहीनत्वाद् भवः गणनायकः। संयोगायोगयोर्योगः पूर्णयोगस्त्वयोगिनः प्रह्लादगणनाथस्तु पूर्णो ब्रह्ममयः परः योगेन तं गणाधीशं प्राप्नुवन्तश्च दैत्यप बुद्धि सा पञ्चधा जाता चित्तरूपा स्वभावतः तस्य माया द्विधा प्रोक्ता प्राप्नुवन्ति ह योगिनः तं विद्धि पूर्णभावेन संयोगायोगर्वजितः क्षिप्तं मूढं च विक्षिप्तम् एकाग्रं च निरोधकं पञ्चधा चित्तवृत्तिश्च सा माया गणपस्य वै क्षिप्तं मूढं च चित्तं च कर्मणि च विकर्मणि संस्थितं तेन विश्वं वै चलति स्वस्वभावतः अकर्मणि च विक्षिप्तं चित्तं जानीह मानद तेन मोक्षमवाप्नोति शुक्लगत्या न संशयः एकाग्रमष्टधा चित्तं तदेवैकात्मधारकम् सम्प्रज्ञातसमाधिस्थं जानीहि साधु सत्तम निरोधसंहितं चित्तं निवृत्तिरूपधारकम् असम्प्रज्ञातयोगस्थं जानीहि योगसेवया सिद्धिर्नानाविधा प्रोक्ता भ्रान्तिदा तत्र सम्मता माया सा गणनाथस्य त्यक्तव्या योगसेवया पञ्चधा चित्तवृत्तिश्च बुद्धिरूपा प्रकीर्तिता सिद्ध्यर्थं सर्वलोकाश्च भ्रमयुक्ता भवन्त्यतः धर्मार्थकाममोक्षाणां सिद्धिर्भिन्ना प्रकीर्तिता ब्रह्मभूतकरी सिद्धिस्त्यक्तव्या पञ्चधा सदा मोहदा सिद्धिरत्यन्तमोहधारकतां गता बुद्धिश्चैव सर्वत्र ताभ्यां खेलति विघ्नपः बुद्ध्या यद्बुध्यते तत्र पश्चान्मोहः प्रवर्तते अतो गणेशभक्त्या स मायया वर्जितो भवेत् पञ्चधा चित्तवृत्तिश्च पञ्चधा सिद्धिमादरात् त्यक्त्वा गणेशयोगेन गणेशं भज भावतः तथा स गणराजस्य मन्त्रं तस्मै ददौ स्वयं गणानां त्वेति वेदोक्तं स विधिं मुनिसत्तम तेन सम्पूजितो योगी प्रह्लादेन महात्मना ययौ गृत्समदो दक्षा स्वर्गलोकं विहाय स प्रह्लादश्च तथा साधु साधयित्वा विशेषतः योगं योगीन्द्रमुख्यं च शान्तिसद्धारकोऽभवत् विरोचनाय राज्यं च ददौ पुत्राय दैत्यपः गणेशभजने योगी सशक्तः सर्वदा भवत् सगुणं विष्णुरूपं च निर्गुणं ब्रह्मवाचकं गणेशेन धृतं सर्वं कलांशेन न संशयः एवं ज्ञात्वा महायोगी प्रह्लादो भेदमाश्रितः हृदि चिन्तामणिं ज्ञात्वा अभजदन्यभावनः स्वल्पकालेन दैत्येन्द्र शान्तियोगपरायणः शान्तिं प्राप्तो गणेशेनैकभावो भवतत्परः शापश्चैव गणेशेन प्रह्लादस्य निराकृतः न पुनर्दुष्टसङ्गेन भ्रान्तो भून्मपि मानद एवं मदं परित्यज्य एकदन्तौ समाश्रयात् असुरोऽपि महायोगी प्रह्लादः स बभूवः एतत् प्रह्लादमाहात्म्यं यः शृणोति नरोत्तमः पठेद्वा तस्य सततं भवेदोप्सितदायकं श्रीप्रह्लादकृतगणेशस्तोत्रं सम्पूर्णम्।